श्रीगणेशाष्टकम्। यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासि जगत्सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः। यतो वह्निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतः स्थावरा जङ्गमवृक्षसङ्घा सदा तं गणेशं नमामो भजामः। यतो दानवा किङ्करायक्षसङ्घा यतश्चारणावारणस्वापदाश्च यतः पक्षिकीटा यतो वीरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षोर्यतः सम्पदो भक्तसन्तोषिका स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपाः यतः शोकमोहो यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा सर्वलोकाहिनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेतीति यक्ता गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासि जगत्सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः। यतो वह्निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतः स्थावरा जङ्गमवृक्षसङ्घा सदा तं गणेशं नमामो भजामः। यतो दानवा किङ्करायक्षसङ्घा यतश्चारणावा। शङ्करश्च। यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षोर्यतः सम्पदो भक्तसन्तोषिका स्युः। यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपाः। यतः शोकमोहो यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः। यतोऽनेकधा सर्वलोकाहिनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठामनोभिः सदा नेति नेतीति यक्ता गृह्णन्ति। परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते। यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासि जगत्सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता। तथेन्द्रादयो देवसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः। यतो वह्निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः। यतः स्थावरा जङ्गमवृक्षसङ्घा सदा तं गणेशं नमामो भजामः। यतो दानवा किङ्करायक्षसङ्घा यतश्चारणावारणस्वापदाश्च। यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षोर्यतः सम्पदो भक्तसन्तोषिका स्युः। यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपाः। यतः शोकमोहो यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः। यतोऽनेकधा सर्वलोकाहिनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठामनोभिः सदा नेति नेतीति यत्ता गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासि जगत्सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः। यतो वह्निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतः स्थावरा जङ्गमवृक्षसङ्घा सदा तं गणेशं नमामो भजामः। यतो दानवा किङ्करायक्षसङ्घा यतश्चारणावारणस्वापदाश्च यतः पक्षिकीटा यतो वीरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षोर्यतः सम्पदो भक्तसन्तोषिका स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपाः यतः शोकमोहो यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा सर्वलोकाहिनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठामनोभिः सदा नेति नेतीति यक्ता गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासि जगत्सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः। यतो वह्निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतः स्थावरा जङ्गमवृक्षसङ्घा सदा तं गणेशं नमामो भजामः। यतो दानवाकिङ्करायक्षसङ्घा यतश्चारणावारणस्वापदाश्च यतः पक्षिकीटा यतो वीरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षोर्यतः सम्पदो भक्तसन्तोषिका स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपाः यतः शोकमोहो यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा सर्वलोकाहिनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेतीति यक्ता गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासि जगत्सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः। यतो वह्निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतः स्थावरा जङ्गमवृक्षसङ्घा सदा तं गणेशं नमामो भजामः। यतो दानवाकिङ्करायक्षसङ्घा यतश्चारणावारणस्वापदाश्च यतः पक्षिकीटा यतो वीरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षोर्यतः सम्पदो भक्तसन्तोषिका स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपाः यतः शोकमोहो यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः। यतोऽनेकधा सर्वलोकाहिनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेतीति यक्ता गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासि जगत्सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः। यतो वह्निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतः स्थावरा जङ्गमवृक्षसङ्घा सदा तं गणेशं नमामो भजामः। यतो दानवा किङ्करायक्षसङ्घा यतश्चारणावारणस्वापदाश्च यतः पक्षिकीटा यतो वीरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षोर्यतः सम्पदो भक्तसन्तोषिका स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपाः यतः शोकमोहो यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च सक्तः यतोऽनेकधा सर्वलोकाहिनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेतीति यक्ता गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासि जगत्सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः। यतो वह निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतः स्थावरा जङ्गमवृक्षसङ्घा सदा तं गणेशं नमामो भजामः। यतो दानवा किङ्करायक्षसङ्घा यतश्चारणावारणस्वापदाश्च यतः पक्षिकीटा यतो वीरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षोर्यतः सम्पदो भक्तसन्तोषिका स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपाः यतः शोकमोहो यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा सर्वलोकाहिनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेतीति यक्ता गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासि जगत्सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः। यतो वह निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतः स्थावरा जङ्गमवृक्षसङ्घा सदा तं गणेशं नमामो भजामः। यतो दानवा किङ्करायक्षसङ्घा यतश्चारणावारणस्वापदाश्च यतः पक्षिकीटा यतो वीरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षोर्यतः सम्पदो भक्तसन्तोषिका स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपाः यतः शोकमोहो यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः। यतोऽनेकधा सर्वलोकाहिनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठामनोभिः सदा नेति नेतीति यक्ता गृह्णन्ति। परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते। यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासि जगत्सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता। तथेन्द्रादयो देवसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः। यतो वह्निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः। यतः स्थावरा जङ्गमवृक्षसङ्घा सदा तं गणेशं नमामो भजामः। यतो दानवा किङ्करायक्षसङ्घा यतश्चारणावारणस्वापदाश्च। यतः पक्षिकीटा यतो वीरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षोर्यतः सम्पदो भक्तसन्तोषिका स्युः। यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपाः। यतः शोकमोहो यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः। यतोऽनेकधा सर्वलोकाहिनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठामनोभिः सदा नेति नेतीति यक्ता गृह्णन्ति। परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते। यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासि जगत्सर्वमेतत्। तथाव्यासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः। यतो वः निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतः स्थावरा जङ्गमवृक्षसङ्घा सदा तं गणेशं नमामो भजामः। यतो दानवा किङ्करायक्षसङ्घा यतश्चारणावारणस्वापदाश्च यतः पक्षिकीटा यतो वीरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षोर्यतः सम्पदो भक्तसन्तोषिका स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपाः यतः शोकमोहो यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा सर्वलोकाहिनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेतीति यक्ता गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासि जगत्सर्वमेतत् तथाव्यासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः। यतो वः निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतः स्थावरा जङ्गमवृक्षसङ्घा सदा तं गणेशं नमामो भजामः। यतो दानवा किङ्करायक्षसङ्घा यतश्चारणावारणस्वापदाश्च यतः पक्षिकीटा यतो वीरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षोर्यतः सम्पदो भक्तसन्तोषिका स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपाः। यतः शोकमोहो यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः। यतोऽनेकधा सर्वलोकाहिनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेतीति यक्ता गृह्णन्ति। परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः।